जानकीकान्तस्मरणं जय जय राम राम। सद्गुरु विठलदास महाराज की जय। आंजनेय मूर्ति की जय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्यास्सु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिं। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषं। वैदेही सहितं सुरद्रुमतले हैमे महामण्टपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं। व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाढ्यं वाक्पटुत्वं च हनूमत्स्मरणात् भवेत्। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। अथ सुन्दरकाण्डः प्रथमः सर्गः। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि। दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवः गवां पतिरिवा बभौ। अथ वैदूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखं। द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ठः पत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतं कामरूपिभिराविष्टम् अभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः। सतस्य गिरिवर्यस्य तलेनागवरायुते तिष्ठन् कपिवरस्तत्र हृदेनागैवा बभौ। ससूर्याय महेन्द्राय पवनाय आत्मयोनये भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। अञ्जलिं प्राङ्मुखः कुर्वन् पवनाय आत्मयोनये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणां दिशं। प्लवङ्गप्रवरैः दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थं समुद्र इव पर्वसु। निष्प्रमाणशरीरः संलिलङ्घयिषुरर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं। स चचाल अचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत्। तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलः बभौ पुष्पमयो यथा
तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्राव मदं मत्तैव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिः निवर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाशैलः विशालाः सुमनश्शिलाः मध्यमेनार्चिषा जुष्टः धूमराजीरिवानलः गिरिणा पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः समहासत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृथुभिः सर्पाः व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददंशुर्दशनैः शिलाः तास्तदा शविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्ज्वलुः पावकोद्दीप्ताः विबिधुश्च सहस्रधा यानि चौषधजालानि तस्मिञ्जातानि पर्वते विषघ्नान्यपि नागानां न शेकुः शमितुं विषं भिद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतुः स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासावभाजनं पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभानि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुणाक्षीबाः रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिताः सस्मितास्तस्थुः आकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सप्रियास्तस्थुराकाशे वीक्षां चक्रुश्च पर्वतं शुश्रुवुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानि विमलेऽम्बरे एष पर्वतसङ्काशः हनूमान् मारुतात्मजः तितीर्षति महावेगः सागरं मकरालयं रामार्थं वानरार्थं च चिकीर्षन् कर्मदुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुधुवे च सरोमानि चकम्पे चाचलोपमः ननादसुमहानादं समहानिवतो यदः आणुपूर्व्येन वृत्तञ्च लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमानो महोरगः बाहु संस्तम्भयामास महापरिघसन्निभौ ससाद च कपिः कट्यां चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरां तेजःसत्त्वं यथा वीर्यम् आविवेश स वीर्यवान् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः रुरोध हृदये प्राणान् आकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरः निकुञ्च्य कर्णौ हनुमान् उत्पतिष्यन्महाबलः वानरान् वानरश्रेष्ठः इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः शरस्वशनविक्रमः गच्छेत्तद्वद्गमिष्यामि
लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् सर्वथा कृतकार्योऽहम् येष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति तस्मिंस्तु वेगात्तेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे उरुवेगोद्धता वृक्षाः मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तदूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः अनुजग्मुर्हनूमन्तं सैन्या इव महीपतिं सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनूमान् पर्वताकारः बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षाः न्यमज्जल्लवनाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ये द्रुमाः अवशीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तत् विचित्रं सागरे अपतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं पुष्पौघेनानुविद्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् तस्याम्बरगतौ बाहु तदृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने सम्प्रकाशेते पर्वतस्थाविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहती परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्यौ इवोदितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा सूर्यस्य मण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रोऽनिलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्पिग्देशेनाभिताम्रेण रराजस महाकपिः महतादारितेनेव गिरिः गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुः जीमूत इव गर्जति केयचा निबदन्त्युल्काः उत्तरान्ताद्विनिसृताः दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशः व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टाः नूरिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः
ससतस्योरुवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिमालानाम् उरसा शैलवर्ष्मणा अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषम् कम्पयामास तुर्भृशम् विकर्षन्नूर्मिजालानि बृहन्ति लवनाम्भसः पुप्लुवे कपिशार्दूलः विकिरन्निव रोदसी मेरुमन्दरसङ्काशान् उद्गतान् स महार्णवे अत्यक्रामत् महावेगः तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदं तदा अम्बरस्थं बिबभ्राज शारदाभ्रमिवाततं तिमिनक्रझषाः कूर्माः दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनैव शरीराणि शरीरिणां प्लवमानं समीक्ष्याथ भुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मेनिरे दशयोजनविस्तीर्णा 30 योजनमायता छायावानरसिंहस्य जले चारुतराभवत् श्वेताभ्रगणराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया वितता लवनाम्भसि शुशुभे स महातेजाः महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासो याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृतैवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इवा बभो हनूमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिना कृष्यमानानि महाभ्रानि च काशिरे प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा ववृषुः पुष्पवर्षाणि देवगन्धर्वचारणाः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरं सिषेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टुवुश्चैनं प्लवमानं विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो महौजसं नागाश्च तुष्टुवुर्यक्षाः रक्षांसि विबुधाः खगाः प्रेक्ष्याकाशे कपिवरं सहसा विगतक्लमं तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सागरेण विवर्धितः इक्ष्वाकुसचिवश्चायं नावसीदितुमर्हति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमम्भसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठः परिघासुन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वाम् उत्तिष्ठ नगसत्तमा स एष कपिशार्दूलः त्वामुपैष्यति वीर्यवान् हनूमान् रामकार्यार्थं भीमकर्मा खमाप्लुतः अस्य साह्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः
अमहीक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेत् सलिलातूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवतां वरः चामीकरमहानाभा देवगन्धर्वसेविता हनूमान् त्वयि विश्रान्तः ततस्येषं गमिष्यति काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यनाभो मैनाकः निशम्य लवनाम्भसः उत्पपातजलात्तूर्णं महाद्रुमलतायुतः ससागरजलं भित्त्वा बभूव अभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः समहात्वा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गानि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः आखिलद्भिरिवाम्बरं तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभं जातरूपमयैः शृङ्गैः भ्राजमानैः स्वयं प्रभैः आदित्यशतसङ्काशः सोऽभवत् गिरिसत्तमः तमुत्थितमसङ्गेन हनुमान् अग्रतस्थितं मध्ये लवनतो यस्य विघ्नोऽयमिति निश्चितः सतम् उच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सततापातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगं जघर्ष च ननाद च तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमा निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखं राघवस्य कुले जातैः उदधिः परिवर्धितः सत्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेष खमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामति तिष्ठत्वं हरिशार्दूल मयि विश्रम्य गम्यताम् तदिदं गन्धवत्स्वादु कन्दमूलफलं बहु तदास्वाद्य हरिश्रेष्ठा विश्रम्य स्वो गमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जरा अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनः यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञा पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुः दिशः सर्वाः गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया
ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षाश्चिच्छेदवज्रेण तत्र तत्र सहस्रशः समामुपगतः क्रुद्धः वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तः प्लवगोत्तमा गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च गृहानकपि सत्तमा प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठः तं नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयतां त्वरते कार्यकालो मे ह्यश्च व्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशीर्भिः अनिलात्मजः अतोर्ध्वं दूरमुत्पत्य हित्वा शैलमहार्णवौ पितुः पन्थानमास्थाय जगाम विमलेऽम्बरे ततश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निलालम्बे जगाम विमलेऽम्बरे तद्वितीयं हनुमतः दृष्ट्वा कर्म सुदुष्करं प्रशंसुसुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टाः तत्रस्थाः तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् परितोषात् सगद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखं साह्यं कृतं त्वया सौम्य विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि भृशं त्वया ततः प्रकर्षमगमत् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरश्शैलः बभूव अवस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरं ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलिमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजेष्यति उपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्त्यम् आवृत्येदमुवाचः मम भक्षः प्रतिष्ठस्त्वम् ईश्वरैः वानरर्षभा अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम्
एवमुक्तः सुरसया प्राञ्जलिः वानरर्षभः प्रकृष्टवदनः श्रीमान् सुरसां वाक्यमब्रवीत्। रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं दूतोऽहं गविष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाकृष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते। एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीत् नातिवर्तेन्मां कश्चिदेशवरो मम। तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना वै नागमाता हनूमतः प्रविश्य वदनं मेद्य गन्तव्यं वानरोत्तमा वर एष पुरा दत्तः मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः। एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसे। इत्युक्त्वा सुरसां क्रुद्धः दशयोजनमायतां दशयोजनविस्तारः बभूव हनुमांस्तदा। तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाप्यास्यं विंशद्योजनमायतं तद्दृष्ट्वा व्यादितं चास्यं वायुपुत्रः सुबुद्धिमान्। दीर्घजिह्वं सुरसया सुघोरं नरकोपमं संक्षिप्य आत्मनः कायं जीमूत इव मारुतिः। तस्मिन् मुहूर्ते हनुमान् बभूव अङ्गुष्ठमात्रकः सोऽभिपत्याशु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते। गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठा गच्छ सौम्य यथा सुखं समानयस्व वैदेहीं राघवेन महात्मना। तत्तृतीयं हनुमतः दृष्ट्वा कर्म सुदुष्करं साधु साध्वितिभूतानि प्रशंसुः तदा हरिं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतकैश्च निषेविते चरिते कैशिकाचार्यैः ऐरावत निषेविते सिंहकुञ्जरशार्दूल पतगोरखवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्रासनि समाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गचिद्भिरलङ्कृते वगताहव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते महर्षिगणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे पिताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वरैः जगामवायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्रकर्षन्मारुतो यथा कालागरुसवर्णानि रक्तपीतसितानि च कपिनाकृष्यमानानि महाभ्रानि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावशीन्दुरिवा भाति निष्पतन् प्रविशन् तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेऽम्बरं निरालम्बं लम्बपक्षैवाद्रिराट्
प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपते छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्पि सहसा पङ्कूकृतपराक्रमः प्रतिलोमेन वातेन महानूरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्ष्यमानस्ततः कपिः ददर्श समहत्सत्त्वम् उत्थितं लवनाम्भसः तद्दृष्ट्वा चिन्तयामास मारुतिः विकृताननं कपिराजेन कथितं सत्त्वमद्भुतदर्शनं छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्राविर्षेव बलाहकः तस्य सा कायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभं घनराजीवगर्जन्ति वानरं समभिद्रवत् स ददर्श ततस्तस्याः विवृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाबलः हास्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वनिराहुना ततस्तस्या नखैस्तीक्ष्णैः मर्मान्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्वा च धृत्या च दाक्षिण्येन निपात्य हि स कपिप्रवरो वेगात् अवृधे पुनरात्मवान् हृत्सा हनुमता पपात विदुराम्भसि स्वयंभुवैव हनुमान् सृष्णः तस्याः विनाशने तां हतां वारनेराशु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारीणि तमूचुः प्लवगोत्तमं भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थमभिप्रेतम् अरिष्टं प्लवतां वरा यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिः धृतिः मतिर्दाक्ष्यं सकर्मसु न सीदति सतैः सम्भावितः पूज्यैः प्रतिपन्नप्रयोजनः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिं ददर्श च पतन्नेव विविधद्रुमभूषितं दीपं शाखामृगश्रेष्ठः मलयोपवनानि च सागरं सागरानूपं सागरानूपजान्द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् समहामेघसङ्काशं समीक्ष्य आत्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारमतिमान्मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युः इति मेने महाकपिः ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः सचारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवीक्षितार्थः ततस्य लम्बस्य गिरेः समुद्रे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेळे महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिराजमूर्ध्नि
कपिस्तु तस्मिन् निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काम् अमरावतीमिव। श्रीहरये नमः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सागरलङ्घनं नाम प्रथमः सर्गः। जानकीकान्तस्मरणं। जय जय राम राम। सद्गुरु विठ्ठलदास महाराज की जय। आंजनेय मूर्ति की जय।